श्रीमद्वामीक रायण प्रार्थना ध्यान श्री, श्री महागणपति ध्यानम् शुक्लांबरदर विष्णु शशिवर्णम चतुर्भुज प्रसन्न व्याप्त अगजानन पद्क गजानन महर्शम अनेकतम तम भक्ताहे वागी शाद्यासु मनसर्था मुपक्रमे यतृतस्तुस्तन्न गजाननम श्री सरस्वती प्रार्थना शारदा शारदाम्भोज वदना वदनां भजे सर्वदा सर्वदास्माकं अस्माकं सन्निधिं सन्निधिं क्रियात् या कुन्तेन्दु तुषार हार धवला या शुभ्रवस्त्रान्विता या वीणा वरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करप्रभृतिभिर्देवैः सदा पूजिता सा मां पातु सरस्वती भगवती निःशेषजाट्यापहा

कूज राम रामेति मधुरम मधुराक्षरम आरुह्य कविता शाखा कोकिलम वाल्मीके वाल्मी मुनि सिंहस्य कविता याति शुण्वराम यस्पि भंसत राम चरितामृत सागर अतृप्तस्तं मुनि वंदे प्राचेतसं अकलमशं श्री आञ्जनेय नमस्क्रिया गोष्पदीकृतवाराशिं मशकीकृतराक्षसं रामायणकथामाला रत्नं वन्दे नीलात्मजम् अञ्जनानन्दनं वीरं जानकी शोकनाशनं कपीशं मक्षहन्तारं वन्दे लङ्का भयङ्करम् आमिषीकृतमार्ताण्डं गोष्पदीकृतसागरम् शग्रीवम् आञ्जनेयं नमाम्यहम् उल्लङ्घ्य सिन्धो सलिलं सलीलं, सलीलं यशोकवन्निं जनकात्मजायाः आदायते नैव तदाह लङ्कां नमामि तं प्राञ्जलिराञ्जनेयम् आञ्जनेयम् अतिपाटलाननं काञ्चना पारिजाततरुमूलवासिनं भावयामि पवमाननन्दनं यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमतराक्षसान्तकं मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूतमुख्यं श्रीरामदूतं शिरसा श्री नमामि श्रीरा श्रीमद् रामायणप्रार्थना वाल्मीकिस्मृतिमन्दरेण मतितः सीता स रमासम्भवः सुग्रीवामर भूरुहोङ्गद गज सौमित्रि चन्द्रोदयः वातोत्पन्नमनिर्विभीषणसुधा पौलस्य हालाहलः श्रीरामायण दुग्धसिन्धुरमलो भूयात्सनः श्रेयसे कर्णाञ्जलिसम्पुटैरहरः सम्यक् पिभत्यादरात् वाल्मीकिवदनारविन्द गलितं रामायणाख्यं मधु जन्मव्याधिजरा विपत्तिमरणैरत्यन्तसौपद्रवं संसारं च विहाय गच्छति पुमान् विष्णोः पदं शाश्वतं तदुपगतसमास सन्धियोगं रघुवरचरितं मुनिप्रणीतं दशशिरसस्य वधं निशामयध्वं वाल्मीकिगिरिसम्भूता रामसागरगामिनी पुनातिभुवनं पुण्या रामायण महानदी श्लोकसारसमाकीर्णं सर्गकल्लोलसङ्कुलं काण्ठग्राह वन्दे रामायणार्णवं वेदवेद्यपरे पुंसि जाते दशरथात्मजे वेद चेत आसी राक्षात्म श्रीराम प्रार्थना वैदेही सहित सुरद्रुम तले हई मे महामंटपे मध्य पुष्पा पुष्पमसने मणिमये वीरासने सुस्थित अग्रे वाचयती प्रपंजन सुव मुभ्य परम व्याख्यान्तम् भरतातिपिः परिवृतं रामं भजे श्यामलम् वामे भूमि सुता पुर हनुमान पश्चात् सुमित्रा सुत हे शत्रु बनो बरत अश्व पाशव दलयोर वा युवरा ने तारा सुतो जाम्बवान मध्ये नील सरोज कोमल रुचिम रामं भजे शामलं माता रामो मत पिता राम बद्रो भ्राता रामो मत सकारा गवेश सर्वस्व मेरामचंद्रो दयालु नान्यम देश न जाने साकेत कुंदवल सौधे महामंटपे प पर्यस्ता गुरधूपीप लिते कर्पूर दीपाजे दीपोज्वले सुग्रीवादाबीत सौमित्रिना लीला मानुष विग्रह रघुवर राम भजे श्याम नमोस्तु रामाय स लक्ष्मय च तस् जनकात्मजाई नमोस्तु रुद्रेन्द्र येभ्यो नमोस्तु चंद्रारकमरुदने